ॐ श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। देवाकृता श्रीगजाननस्तुतिः। देवाऊचुः गजाननाय पूर्णाय साङ्ख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब आयते परसुधारक मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे गुहाग्रजाय देवाय शिवपुत्राय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णुआदीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूयप्रदाय ते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन। वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः सुकादयश्च शेषाद्या स्तोतुं सक्ता भवन्ति न। तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना गजाननं प्रणेमुस्तमेवमुक्त्वा शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः। फलश्रुतिः श्रीगजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते देवा ब्रह्मभूयप्रदायकम्। देवाऊचुः गजाननाय पूर्णाय साङ्ख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब आयते परसुधारक मूषकवाहनायैव विघ्नेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे गुहाग्रजाय देवाय शिवपुत्राय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णुआदीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूयप्रदाय ते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः। लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन। वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः सुकादयश्च शेषाद्या स्तोतुं सक्ता भवन्ति न। तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना गजाननं प्रणेमुस्त
मेवमुक्त्वा शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः फलश्रुतिः श्रीगजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते देवा ब्रह्मभूय प्रदायकम् देवाऊचुः गजाननाय पूर्णाय साङ्ख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब आयते परसुधारक मूषकवाहनायैव विघ्नेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे गुहाग्रजाय देवाय शिवपुत्राय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूयप्रदाय ते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवताः सुकादयश्च शेषाद्यास्तोतुं सक्ता भवन्ति न तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना गजाननं प्रणेमुस्तमेवमुक्त्वा शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः फलश्रुतिः श्रीगजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते देवा ब्रह्मभूय प्रदायकम् देवाऊचुः गजाननाय पूर्णाय साङ्ख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब आयते परसुधारक मूषकवाहनायैव विघ्नेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे गुहाग्रजाय देवाय शिवपुत्राय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूय प्रदाय ते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवताः
सुखादयश्च शेषाद्या स्तोतुं सक्ता भवन्ति न तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना गजाननं प्रणेमुस्तमेवमुक्त्वा शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः फलश्रुतिः श्रीगजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते देवा ब्रह्मभूय प्रदायकम् देवाऊचुः गजाननाय पूर्णाय साङ्ख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब आयते परसुधारक मूषकवाहनायैव विघ्नेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे गुहाग्रजाय देवाय शिवपुत्राय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूय प्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवताः सुखादयश्च शेषाद्या स्तोतुं सक्ता भवन्ति न तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना गजाननं प्रणेमुस्तमेवमुक्त्वा शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः फलश्रुतिः श्रीगजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते देवा ब्रह्मभूय प्रदायकम् देवाऊचुः गजाननाय पूर्णाय साङ्ख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब आयते परसुधारक मूषकवाहनायैव विघ्नेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे गुहाग्रजाय देवाय शिवपुत्राय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूय प्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते
तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः सुकादयश्च शेषाद्या स्तोतुं सक्ता भवन्ति न तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना गजाननं प्रणेमुस्तमेवमुक्त्वा शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः फलश्रुतिः श्रीगजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते देवा ब्रह्मभूय प्रदायकम् देवाऊचुः गजाननाय पूर्णाय साङ्ख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब आयते परसुधारक मूषकवाहनायैव विघ्नेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे गुहाग्रजाय देवाय शिवपुत्राय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूय प्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः सुकादयश्च शेषाद्या स्तोतुं सक्ता भवन्ति न तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना गजाननं प्रणेमुस्तमेवमुक्त्वा शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः फलश्रुतिः श्रीगजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते देवा ब्रह्मभूय प्रदायकम् देवाऊचुः गजाननाय पूर्णाय साङ्ख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब आयते परसुधारक मूषकवाहनायैव विघ्नेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे गुहाग्रजाय देवाय शिवपुत्राय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवत विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूय प्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः
गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किं स्तुमस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवताः सुकादयश्च शेषाद्या स्तोतुं सक्ता भवन्ति न तथापि संस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना गजाननं प्रणेमुस्तमेवमुक्त्वा शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः फलश्रुतिः श्रीगजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते देवा ब्रह्मभूयप्रदायकम्।